दर्शनादि प्रातीकर सिद्ध्यर्थेन मुन्न विशेषतः समस्त भक्त महाजनानां जातकेषु आदित्यादि नवग्रह दोष निवृत्तीकर सिद्ध्यर्थाय नमः। सूर्य चन्द्र अंगारः बुध बृहस्पति शुक्र शनैश्चर राहु केतु आदित्यादि नवग्रह दोष निवृत्तीकर सिद्ध्यर्थाय नमः। जातकेषु स्त्री शाप वृक्षशाप सर्पशाप गोशाप भूशाप सर्वशापदोष निवृत्तीकर सिद्ध्यर्थाय नमः। सुमङ्गलीनां दीर्घ सौमाङ्गल्य प्राप्तीकर सिद्ध्यर्थाय नमः। गृहेषु अष्टलक्ष्मी नित्यनिवास स्वामी अनुग्रहं प्रसाद सिद्ध्यर्थाय नमः। तुलिस्थापनेषु कुबेर कटाक्ष अभिवृद्ध्यर्थाय नमः। कुबेर महालक्ष्मी अनुग्रहं प्रसाद सिद्ध्यर्थाय नमः। वर महालक्ष्मी अनुग्रह प्रसाद सिद्ध्यर्थाय नमः। वरलक्ष्मी विशेष पुण्यजनेषु पूर्वाङ्ग पूजाख्यं स्थल शुद्ध्यर्थम् आत्मशुद्ध्यर्थं सर्व उपकरण शुद्ध्यर्थं सर्व वस्तु शुद्ध्यर्थं शुद्ध्यर्थ शुद्ध पुण्याहवाचन पूजां पुरस्तर महा अभिषेक अलङ्कार पूजा महामत्यकरिष्यक्षता उत्तरदोणिरस्यम् अपोपस्पृश्य महागणपतये नमः इति प्रार्थ्य वक्रतुण्ड महाकायां सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देवो सर्वकार्येषु सर्वदा। महागणपतये नमः। सकलाराधने सुवर्चितं परां कार्यं दत्त्वा शोभनार्थे क्षेमाय पुनरागमनाय च वरुणकम्भम् अस्येनं वृक्ष कवचेनाववन्द्य ॐ हों आधारशत्रे नमः आनन्दाय नमः धर्माय नमः ज्ञानाय नमः वैराग्याय नमः ऐश्वर्याय नमः भक्ताय नमः भक्तस्योपरे वरुणासनाय नमः वरुणमूर्तये नमः वरुणाय नमः नागपाशधनुमट्टोर्तोगतविग्रहं षडाङ्गदवनं ध्यायेतो वरुणं महरासनं विद्यादेहाय नमः नेत्रेभ्यो नमः ॐ जृम्भगायत्रे पाठहस्ताय धीमहि तन्नो वरुणप्रचोदयात् महावरुणाय नमः आवाहनादि जैनमुद्रान्तं मकरमुद्रान्तं रक्ष्य पाद्याचमनार्घ्याणस्त्वा स्नानाचोपचाराणि विधाय अनन्तरम् आचमनं समर्प्य ॐ वं वरुणाय नमः ॐ प्रचेतसे नमः ॐ स्वरूपिणे नमः अपाम्पदगे नमः मकरवाहनाय नमः पाठदत्ताय नमः जलाधिपतये नमः ॐ वरुणाय नमः नानाविधपरिमళपत्र पुष्पार्चनानि समर्पयामि धूपदीपनैवेद्यम् आराधनं दत्याद धूपं दर्शयामि भूर्भुवस्वः।